नमामीश्वरं सच्चिदानंद। बताओ, नमामीश्वरं सच्चिदानंद रूपं लसत्कुण्डलं गोकुले भ्राज मानम यशोदाभियोलूखलाब्दा वमानम परमृष्टमत्यन्ततोद्रुते गोप्या रुदन्तमुहुर्नेत्रयुग्मं व्रजन्तं करं भोजयुग्मेन शातङ्क नेत्रं मुहुश्वासकम्पात्रिरेखाङ्क कण्ठं स्थितग्रैव दामोदरं भक्ति बद्धम् इति द्रक्स्वलीलाभिरानन्द कुण्डे स्वघोषं निमज्जन्तमाख्या पयन्तं तदीयेषु तग्नेषु भक्तैर्जितत्वं। जितत्वम होता है, जित्यम नहीं होता है। पुनः प्रेम तस्तंभ शतावृत्ति।